येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्राहन्ति च नैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टूयमानोक्तगुणो विभुर्विजयतेतराम्। सूत्रमस्ति अद्यतनं ऋदुपथात् च अक्लृपि श्रुतेः इति सूत्रं तस्य अग्रिमं विवरणं। ह्यः वयं सूत्रं दृष्टवन्तः, सूत्रार्थमपि चर्चितवन्तः, तदाधारेण उदाहरणद्वयमपि दृष्टम् अस्माभिः। सूत्रार्थः तु क्लृप् अनन्तरं चृत् इति धातुद्वयं त्यक्त्वा ऋदुपथात् धातोः ऋकारः उपधायां भवति। तादृश धातोः किं भवति, तत्र केप्पु प्रत्ययः भवति इति उक्तम्। केप्पु प्रत्यये सति तत्र रूपद्वयम् अस्माभिः दृष्टम्। एकं तु वृत्त्यं, वृत् धातु वृत्त्यं, वृथ धातु वृद्ध्यम् इति रूपद्वयम् अस्माभिः ह्यः चर्चितम्। क्लृप् अनन्तरं चृत् इति धातुद्वयम्, एतयोः तत्र व्यावृत्तिः अस्ति। अयं नियमः अत्र न भवति। अर्थात् एताभ्यां धातुभ्यां तत्र किं न भवति, केप्पु प्रत्ययः न भवति। यदि केप्पु प्रत्ययः न भवति चेत् तत्र पुनः किं भवति, हलन्तलक्षण ण्यत्तु प्रत्ययः भवति। ऋहलोर्ण्यत् इति ण्यत्तु प्रत्ययः भवति। तर्हि तदेव तत्र उक्तं, क्लृपि चित्योस्तु न इति तत्र उक्तमस्ति। यदा वार्तिके अत्र कौमुद्यां टेक्स्ट् पश्यतु, क्लृपि चृत्योस्तु किं भवति, कल्प्यं चर्त्यम् इति रूपद्वयं भवति। कल्प्यं चर्त्यम् इति रूपद्वयं भवति। तत्र द्रष्टुं शक्यते, भवन्तः पश्यन्तु। क्लिपि चृत्योस्तु इति अस्ति। क्लिपि चृत्योस्तु तत्र किं भवति, केप्पु प्रत्ययः न भवति। केप्पु प्रत्ययः न भवति इति कृत्वा तत्र किं भवेत्, तत्र ऋहलोर्ण्यत् इति ण्यत् प्रत्ययः भवति। तत्र पश्यामः वयम् एकवारं। तत्र एकधातु प्रथमधातु अस्ति क्लुप् इति धातु अस्ति। तदनन्तरं द्वितीयधातु अस्ति, कः धातु अस्ति, चृत् इति धातु अस्ति। वयम् एकवारं केवलं तद् दृष्ट्वा अग्रे गच्छामः। क्लुप् धातु पश्यामः। क्लुप् अस्ति खलु, क्लुप् इति मुद्रणमेव किञ्चित् कष्टं। पश्यामः तथापि। क्ल इदानीं ह्रस्वः क्ल इति क्लुप् इति क्लुपि इति अस्ति। एकवारं पश्यामि अहं, भवति वा इति। भवति चेत् भाग्यम्, अन्यथा न आगच्छति। क्लुप् इति अस्ति, तत्र मूलधातुः अस्ति क्लुप्। क्लुप् इति मूलधातुः अस्ति। क्लुप् अनन्तरं चृत् इति धातुद्वयम्। एकवारं पश्यामः, पुनरपि अहं पश्यामि। तत्र किम् अस्ति, तत्र सवर्णः मुद्रणे न आयाति। एकवारं ममापि तत्र किञ्चित् संशयः अस्ति, कथं तस्य मुद्रणं भवति इति।
पश्यामः एकवारम् इतोपि न आयाति तत्र अस्तु नाम तत्र क्लुप् धातु अस्ति अनन्तरं पश्यामः क्लु इति तत्र मुद्रणे तु न आयाति अहं न शक्नोमि तत्र कर्तुं पुनः अहम् अनन्तरं प्रेषयिष्यामि भवते तस्मिन् विषये विवरणम् अनन्तरं यदा इदानीं समयनाशं न करोमि अस्तु नाम क्लुप् धातु क्लुप् कल्प्यम् इति रूपं भवति क्लुप् धातोः तत्र ण्यत्तु प्रत्ययः भवति प्रक्रियां तु पश्यामः वयं क्लुप् धातु तत्र किं भवति क्लु क्लुप् प्लस् ण्यत् इति भवति क अनन्तरं ळ क्लुप् इति भवति एकनिमेषः फोंट सैज़् वर्तते तत्र कथं भवति तत्र क्लुप् इति अस्ति क्लुप् इत्यस्मात् किं भवति क्लुप् अनन्तरं य ण्यत् भवति तत्र एवम् अस्ति उपधा अस्ति उपधा मध्ये गुणः भवति उपधा गुणः भवति चेत् ल इत्यस्य स्थाने अल इति भवति पुगन्धलघुपथस्य तेन किं भवति कल इति भवति अनन्तरं प इति भवति अनन्तरं य पश्यतु कल्प तदनन्तरं कल्प्य इति रूपं भवति कल्प्य इति प्रातिपदिकं भवति तस्मात् कल्प्य इति प्रातिपदिकात् सुप्रत्यय अमादेशे पूर्वरूपे कल्प्यम् इति रूपं भवति तत्र कल्प्यम् इति रूपं भवति तद् प्रक्रिया तु सरला अस्ति भवन्तः जानन्ति इतः पूर्वमपि अस्माभिः बहुवारं दृष्टा प्रक्रिया अस्ति तत् समान प्रक्रिया भवति अपरधातु अस्ति तत्र पुनः अस्ति अपरधातु अस्ति चृति धातु अस्ति चृति इति धातु अस्ति श्र पश्यामः एकवारम् अहं तत्र दर्शयितुं शक्नोमि चेत् दर्शयामि श्र इति धातु एतत्तु दृश्यते श्रुत धातु अत्र भवन्तः द्रष्टुं शक्नुवन्ति श्रुति हिंसा ग्रन्थनयोः इति धातु अस्ति श्रुति हिंसा ग्रन्थनयोः इति तस्मिन् अर्थे श्रुतति इत्यादि रूपाणि भवन्ति तुतादिगणे अस्ति श्रुतति श्रुततः श्रुतन्ति इति धातु टू किल टू डिस्ट्रॉय टू हर्ट टू स्ट्रिंग इत्यादि अर्थेषु भवति तत् तर्हि तस्मात् धातोः अपि एवमेव भवति चृ इत्यस्य चर् इति भवति चृ इत्यस्य चर् इति भवति मूलधातु अस्ति श्रुत अस्ति चृ अनन्तरं त चृ अनन्तरं त इति चृत इति धातु भवति ण्यत् ण्यत् इत्युक्ते या पुगन्धलघुपथस्य इति सूत्रेण किं भवति चर् इति भवति अनन्तरं त इति भवति तर्हि चर्त इति भवति अनन्तरं य इति भवति तदनन्तरं मिलित्वा चर्त्य इति प्रातिपदिकं भवति चर्त्य इति प्रातिपदिकं भवति चर्त्य इति प्रातिपदिकं भवति तस्मात् सुप्रत्यये पुनः सुप्रत्ययः सुप्रत्ययामादेशे पूर्वरूपे तत्र चर्त्यम् इति रूपं भवति एवं तत्र नपुंसकलिङ्गे रूपं भवति चर्त्यम् इति अस्ति इति रूपं भवति राइट इति रूपद्वयं तत्र दत्तमस्ति उभयत्रापि केप् प्रत्ययः नास्ति तत्र व्यावृत्तिः अस्ति तत्र सूत्रे ऋतुपदाच्च अक्लिपि अश्रुतेः इति अस्ति खलु श्रुत् अपि श्रुति अनन्तरं क्लिपि एतयोः द्वयोः धातोः तत्र व्यावृत्तिः अस्ति तत्र न भवति इत्यर्थः इदानीम् अपरः कश्चन प्रश्नः अत्र आचार्यः कस्मिन् विषये चर्चा इतोपि अस्ति
तपरकरणं किम् इति तत्र एक दलप्रयोजनं प्रतिपादयति। तत्र ऋत् इति तपरकरणम् अस्ति, ऋत् इति अस्ति, ऋत् इति दीर्घ तत्र ऋकार तपरकरणं ऋकारः इति किमर्थं तपरकरणम् इति किमर्थम् इति तत्र तर्हि उक्तं तत्र ऋकारः ऋकारस्य तु सर्वत्र प्रयोगः अस्ति खलु ह्रस्व दीर्घ प्लुत इति प्रयोगः भवति तत्र केवलं ह्रस्वस्य ऋकारस्यैव तत्र उपधायां ग्रहणं कर्तव्यं यदि दीर्घ ऋकारः उपधायां भवति तर्हि तादृश तत्र तु एतत् न भवति इति तत्र दर्शयितुम् आचार्यः तत् कृतवान् इति तत्र किमस्ति तदेव वदति तपरकरणं किं कृत् इति धातु अस्ति कृत् इति धातु कृत् कीर्तनं करोति इत्यर्थे कृत् इति धातु अस्ति तत्र पश्यतु ऋकारः अस्ति परन्तु दीर्घः अस्ति उपधायां कृत् इत्यत्र ऋकारः अस्ति तत्रापि तत्र अहं न पश्यामि अहं कर्तुं प्रयत्नं करोमि परन्तु भवति वा इति मम संशयः कारण मुद्रणार्थं तथा तादृश एतत् नास्ति सर्चिंग कृते तत्र धातुपाठे एकवारं पश्यामः तथापि कृ इति अस्ति न भवति अस्तु नाम अनन्तरं पश्यामः अहं करिष्यामि भवते तद् द्वयमपि अहम् अनन्तरं दृष्ट्वा प्रेषयिष्यामि इदानीं मया तु अग्रे कृत्वा स्थापनीयं भवति कृत् इति भवति तत्र डबल् ऋ भवितुम् अहं तस्य टैपिङ्ग् न जानामि तत्र कोऽपि जानाति चेत् वक्तुं शक्नोति परन्तु मम तु फोन्ट्स् मध्ये तन्न दृश्यते तत्र रु इति दीर्घं कर्तुं तथा नास्ति कृ इति करोति चेत् तद् रूपमपि सम्यक् न भवति तेन कारणेन अहम् एतस्य रूपसिद्धिं यदा अनन्तरं सिम्रन् भवति लिखित्वा स्थापयति अस्तु कृ इति धातुः भवति कृ इति भवति चेत् तत्र कृ इति दीर्घान्त धातु दीर्घऋकारः भवति चेत् तत्र ण्यत् भवति ण्यत् प्रत्ययः भवति कारणं तत्र किमस्ति ऋतुपध इति निर्देशेन दीर्घऋकारः यदि उपधायां भवति दीर्घऋकारः उपधायां भवति तत्र तु अयं नियमः नास्ति केप् प्रत्ययः न भवेत् तत्र ण्यत् प्रत्ययः भवति तत्र पुनः किं भवति अनन्तरं तत्र ऋत इद्धातोः इति सूत्रमस्ति ऋत इद्धातोः इति सूत्रेण तत्र किं भवति तत्र एतद् भवति ऋकारस्य स्थाने इ इति आदेशः भवति ऋकारस्य स्थाने इद्धातोः इति अस्ति तत्र ऋत इद्धातोः इति तत्र पश्यतु अत्र सूत्रं दृश्यते एतत् सूत्रमस्ति ऋत इद्धातोः इति सूत्रमस्ति दीर्घ ऋकारान्त पश्यतु अत्र सूत्रमपि भवन्तः अत्र रूपमपि भवन्तः द्रष्टुं शक्नुवन्ति कृ इति अस्ति अहमेकवारं पश्यामि इदानीं किञ्चित् अत्र पश्यामः आम् किञ्चित् अहं सक्सेस् अभवन् तत्र इदानीं पश्यतु तत्र या आगतमस्ति कृ या आगतमस्ति कृ या आगतमस्ति पश्यतु कृ इति धातुः भवति कदाचित् एतदेव अपरत्रापि वयं सक्सेस् कर्तुं शक्नुमः वा इति अहं पश्यामि पश्यतु कृ इति भवति कृ हिंसायाम् इति तत्र कृ इति द्वित्रिधातवः सन्ति तत्र कीर्त्य इति भवति कृ हिंसायाम् इति अपि अस्ति कृ विक्षेपे इति अस्ति कृ हिंसायां पुनः अस्ति कृत् संशब्दने इति अस्ति तत्र कीर्त्यम् इति रूपं भवति तत्र भिन्न भिन्न प्रयोगेषु सन्ति किमपि वा भवतु वयं स्वीकृत्य पश्यामः तत्र कृणाति इति एतत् पश्यतु तत्र कृणाति इति ऋत इद्धातोः इति सूत्रेण तत्र किं भवति कृ इत्यस्मात् या भूतं तदनन्तरम् इकारः भवति ऋ इत्यस्य स्थाने ऋत इद्धातोः इति पश्यतु एतेन सूत्रेण ऋकारस्य किं भवति ऋकारस्य स्थाने दीर्घ ऋकारान्त धातोः अङ्कस्य अन्तिमवर्णस्य इकारादेशः भवति इत्यर्थः इकारादेशः भवति दीर्घ ऋकारान्त धातोः अङ्कस्य अन्तिमवर्णस्य ऋकारः भवति अत्र अन्तिमवर्णः अत्र ऋ इत्येव अस्ति
कृ इति अस्ति, कृ इत्यस्य अन्तिमवर्णः नाम ऋ अस्ति, तर्हि तस्य ऋकारस्य स्थाने किं भवति, इकारः आदेशः भवति। तर्हि इकारः आदेशः भवति चेत् रपरः भवति, रपरः भवति, उरण्डपरः इति नियमः अस्ति। तेन कारणेन किं भवति, अत्र किर् इति भवति, किर् इति भवति, तत्र किर् इति किर् इति कि अनन्तरं कि अनन्तरं ऋ इति भवति, कि ऋ इति भवति, किर् अनन्तरं तत्र य इति भवति, किर् य इति भवति, किर् य इति भवति। तदनन्तरं तत्र तत्र कृ इति भवति, कृ धातु ततः केप् ऋकारोपधधातु अस्ति, केप् न भवति, तेन कारणेन तत्र परकरणं कृतमस्ति इति। कृत् कृत् इति धातु अस्ति, ऋकारः अस्ति खलु, तत्र हलिच इति पुनः किं किं जातम् इति पश्यामः। कृ एकवारं पुनः पश्यामः, कृ त इति अस्ति, कृ त मूलतः कृत् इति धातु अस्ति, तर्हि कृत् इति अस्ति, या इदानीं किर त या, तदनन्तरं पुनः हलिच इति एकं सूत्रमस्ति, हलिच हलिच इति एकं सूत्रमस्ति, हलिच इति सूत्रेण तत्र दीर्घः भवति, हलिच इति सूत्रेण दीर्घः भवति। तत् सूत्रमपि अहं केवलं दर्शयामि, एतत् सर्वम् इदानीं विवरणं कर्तुम् अहं न शक्नोमि, भवन्तः अपि द्रष्टुं शक्नुवन्ति। अनन्तरं हलिच इति सूत्रं केवलम् अहं दर्शयामि, अत्र हलिच इति सूत्रमस्ति, पश्यतु। तत्र किमस्ति, रोः धातोः उपधायाः इकः हलि दीर्घः भवति इति। रेफ वकारान्त धातोः, यदि यस्य धातोः अन्ते रेफः अस्ति अन्यथा वकारः अस्ति, तस्मात् पुनः किं भवति, उपधाभूतस्य इक् वर्णस्य हल् वर्णे परे दीर्घादेशः भवति इति तत्र सूत्रार्थः, हलिच इति सूत्रमस्ति। तर्हि तदाधारेण अत्र किं भवति, अत्र अग्रे गच्छामः वयं, तत्र कीर्त्य इति भवति, कीर्त्य इति भवति, एतत् रूपम्, एतत् प्रातिपदिकं भवति, कीर्त्य इति। कीर्त्यानन्तरं सुप्रत्यय अमादेशे पूर्वरूपे कीर्त्यम् इति तत्र रूपं भवति, कीर्त्यम् इति। तर्हि अत्र सूत्रद्वयम् अस्माभिः नवीनं दृष्टम्, एकं ऋत इद्धातोः इति एकं सूत्रं, हलिच इति अपरं सूत्रम् इति सूत्रद्वयम् अस्मिन् उदाहरणे। वस्तुतः वयं सिद्धान्तकौमुद्याः अन्तिमे प्रकरणे स्मः, तेन कारणेन एतानि सर्वाणि सूत्राणि आदौ आगतानि सन्ति, तेन अस्माकं किञ्चित् कठिनता भवति। ये पूर्वतन अभ्यासं येषां नास्ति अभ्यासः, तेषां कृते किञ्चित् कष्टं भवति, परन्तु चिन्ता नास्ति, तेन कारणेनैव अहं तानि सूत्राणि अत्र दर्शयामि, तानि सूत्राणि अत्र वदामि च, यावत् शक्यम् अहं प्रयत्नं करिष्यामि, परन्तु अधिकं विवरणं कर्तुं न शक्नोमि। यदि अधिकं विवरणार्थम् अहं तत्र गच्छामि तर्हि अस्माकं विषयः अग्रे न गच्छेत्। अस्तु नाम, इदानीं तावत् पर्याप्तम्, एतत् सूत्रस्य विवरणम् इदानीं वयम् अत्र एकं वाक्यम् इतोपि अस्ति, अनित्य ण्यन्ताद् चुरादयः इति निजभावे ण्यत् निजन्ताद् तु यतेव इति। तत्र एवमस्ति, तत्र चुरादिगणे यण्निच्छु भवति, चुरादिगणे ये धातवः भवन्ति तत्र निच्छु भवति, ते सामान्यतः अनित्याः भवन्ति, एवं तत्र नित्यं नास्ति। तद् यदा तिङन्तप्रकरणे वयम् अवगन्तुं शक्नुमः। तर्हि तत् केवलम् इदानीं जानातु, चुरादिगणे तत्र सामान्यतः चुरादि धातु अस्ति खलु, सामान्यतः ते सर्वे अनित्यण्यन्ताः भवन्ति। तेन यत्र निच् नास्ति तस्मिन् पक्षे ण्यत् भवति, तत्र निजन्तपक्षे अचो यत् इति सूत्रेण तत्र यत् भवति इति तत्र एकवाक्यमस्ति, अनित्यण्यन्तात्, अनित्यण्यन्तात् अर्थात् यत्र ण्यन्त अनित्यपक्षे यत्र निच् न भवति इति चुरादि धातु भवति, चुरादि धातु
निच् न भवति इति पक्षे ण्यत्तु प्रत्ययः भवति। तदनन्तरं निचन्तपक्षे अचो यत् इति यत्तु प्रत्ययः भवति इति एकं वाक्यम् अत्र अस्ति। केवलं वाक्यम् इदानीं तावदेव मनसि स्थापयतु, तदनन्तरं वयम् अग्रे पश्यामः, चिन्ता नास्ति। यदा यदा समयानुसारम् एतादृशानां विवरणं करिष्यामि। सद्यस्थितौ एवं चिन्तनीयं, तत्र ण्यन्त चुरादिकरणधातवः निच् पक्षः अपि अस्ति, निच् अभावपक्षः अपि अस्ति। निच् अभावपक्षे ण्यत् इति प्रत्ययः ऋहलोर् ण्यत्तु प्रत्ययः भवति। निचन्तपक्षे अचो यत् इति यत्तु प्रत्ययः भवति इति सामान्यम् इदानीम् अवगच्छतु। तावत् पर्याप्तं, वयम् अग्रे गच्छामः। अस्माकम् अग्रिमं सूत्रम् अस्ति ईचखनः इति सूत्रम्। अग्रिमं सूत्रम् ईचखनः इति। ईचखनः 28 नंबर किमस्ति भो? 60 अस्ति खलु? 2860 ईचखनः इति सूत्रमत्र आयाति। पश्यतु, ई च खनः इति त्रिपदं सूत्रम् इति अस्ति। ई च खनः इति त्रिपदं सूत्रं। तत्र ई इति वस्तुतः लुप्तविभक्तिकम् अस्ति। ई इति प्रथमा विभक्त्या विपरिणम्यते इति उक्तम्। ई इति लुप्तप्रथमाकम्, अर्थात् तत्र वस्तुतः प्रथमा विभक्ति, परन्तु प्रथमा विभक्ति प्रत्ययः तत्र लुप्तः अस्ति। तत्र इदानीं दर्शितः नास्ति, केवलम् ई इति अस्ति। ई इत्युक्ते प्रथमा एकवचनम् इति अस्माभिः ज्ञातव्यम्। ई इति लुप्तविभक्तिकम् इति, लुप्तप्रथमा। च इति अव्ययम्, खनः इति पंचमी एकवचनम्। खनः इति पंचमी एकवचनम्, पंचम्यन्त शब्दः। चकारेण तत्र क्यप्प इति तत्र अनुवृत्ति भवति। तत्र क्यप्प इत्यस्य क्यप् इति अनुवर्तते। तत्र चकारात् क्यप् इति भवति, क्यप् इति भवति। तत्र किं किं भवति इति पश्यामः। सूत्रार्थः तु घन इति धातु, घन धातोः क्यप् प्रत्ययः भवति इत्यर्थः। घन धातोः क्यप् प्रत्ययः भवति। अनन्तरं किं भवति? प्रकृति, तत्र ईकार आदेशः अपि भवति इत्यर्थः। प्रकृतौ इति धातौ ईकारः अन्तादेशः, ईकारः अन्तादेशः भवति। पश्यतु, अत्र काशिकायां खनेः धातोः क्यप् प्रत्ययः भवति, ईकारस्य अन्तादेशः भवति। ईकारस्य अन्तादेशः भवति। ईकारः अन्तादेशः भवति इत्युक्ते खन इत्यत्र किं भवति? खनु अवधारणे इति खनु धातोः ईचघनः इति तत्र क्यप् प्रत्ययः, तदनन्तरं तत्र अन्तिमः नकारः भवति। तस्य नकारस्य स्थाने ईकारादेशः भवति, ईकारादेशः भवति इति सूत्रार्थः। सूत्रार्थः स्पष्टः। खन इति धातु, धातोः क्यप् प्रत्ययः भवति भावार्थे वा कर्मार्थे। पुनः विशेषः नाम खन धातोः यः नकारः भवति तस्य नकारस्य स्थाने ईकारः आदेशः भवति, ईकारः अन्तादेशः भवति इति तत्र ईकारान्तादेशः भवति इति तत्र वदति। सिद्धान्तकौमुदीकारः तस्मिन् विषये अधिकं किमपि नास्ति, चात् क्यप् इति उक्तवान्। इत्युक्ते ई इत्यस्य घनः ईकारः अन्तादेशः, चकारग्रहणेन क्यप् प्रत्ययः इति तत्र कौमुदीकारस्य मतं। बालमनोरमायामपि तस्मिन् विषये अधिकविवरणं किमपि नास्ति। ईचखनः चात् क्यप् इति, खनेः क्यप् स्यात्, प्रकृतेः ईकारः अन्तादेशश्च इत्यर्थः। यदि प्रौढं बालमनोरमायाम् एतस्य अर्थः अस्ति। पश्यतु, सूत्रार्थः खनेः क्यप् स्यात्, प्रकृतेः ईकारः अन्तादेशश्च, ईकारः अन्तादेशः भवति इत्यर्थः। तर्हि स्पष्टमस्ति। इदानीं तत्र अधिकविवरणस्य आवश्यकता नास्ति। वयं पश्यामः, प्रक्रियां दृष्ट्वा पश्यामः। तत्र प्रथमं तु वयम् एवं धातुं पश्यामः। कः धातुः अस्ति? खन इति धातुः अस्ति। खन धातु,
खनु धातु तत्र खनु अवतारणे इति यदा टु डिग् यदा खननं करोति इति खनति यदा वयं जानीमः न यदा खननादिकं करोति उद्खननम् इत्यादि शब्दः भवति तत्र खनु अवधारणे इति भुवादिगणपठित धातु उभयपदी अस्ति खनति इत्यपि रूपमस्ति खनते इत्यपि रूपमस्ति खनति खनतः खनन्ति खनते खनयते खनन्ते इति रूपमस्ति तर्हि एषः धातुः एतस्य निचखानाधिकक्रोधः निचखान इति प्रयोगः सर्वत्र दृश्यते रघुवंशे तु तत्र नि उपसर्गपूर्वकरूपमेतस्य दृश्यते अस्तु नाम वयं प्रक्रियां पश्यामः तत्र अस्माकं हस्ते इदानीं खन इति धातु अस्ति तस्मात् क्यप्पु प्रत्ययः तत्र किं भवति खन खन धातु या इति भवति खनयातु या इति भवति तत्र इदानीं किं भवति यप् क्यप् प्रत्ययः आगतः इदानीम् अन्तिमनकारः भवति अन्तिमनकारस्य स्थाने ईकारः आदेशः भवति ईकारः आदेशः भवति चेत् किं भवति तत्र ख इति अस्ति तदनन्तरं नकारस्य स्थाने इ इति आदेशः भवति नकारस्य स्थाने अनन्तरं य इति भवति तर्हि तदनन्तरं पुनः किं भवति ख प्लस इ इति अस्ति तर्हि अकार ईकारयोः आद्गुणः इति सूत्रेण गुणः भवति आद्गुणः इति सूत्रं तु भवन्तः जानन्ति गुणविधायकं सूत्रं तेन किं भवति खे इति भवति गुणः भवति चेत् खे इति भवति खे इति भूत्वा तदनन्तरं पुनः या तर्हि खेय इति रूपं भवति खेय अनन्तरं सुप्रत्ययः खेय इति सुप्रत्ययः खेय इति भवति खे अनन्तरं य अनन्तरं सुप्रत्ययस्य अमादेशे पूर्वरूपे खेयम् इति रूपं भवति खेयम् इति खननं कर्तुं योग्यम् इत्यर्थे खेयम् इति शब्दः खननं कर्तुं योग्यं खेयं खेयः प्रदेशः यदा खेयः प्रदेशः चेत् खननार्थं योग्यः प्रदेशः इत्यर्थः इति खेयः इति तत्र आचार्यः कौमुदीकारः वदति तत्र किमस्ति ईच इति ह्रस्वपाठः सुवचः इति तत्र ई इति करणस्य आवश्यकता नास्ति तत्र तत्र ह्रस्व इकारान्तः क्रियते चेदपि तत्र गुणः भूत्वा तत्र खेयम् इति भवति इति आचार्यस्य मतं कस्य मतं ई इति कृतमस्ति खलु अत्र ईकारादेशः कृतः तस्मिन् स्थाने यदि ई इति आदेशः क्रियते चेदपि कार्यं तु भवत्येव तत्र ईकार निर्देशस्य आवश्यकता नास्ति एकमात्रा लाभः भवति स्म इति कौमुदीकारस्य मतम् एकमात्र तत्र लाभः भवति स्म इति अस्ति अर्थात् ई इति करोति चेदपि इ इति करोति चेदपि तत्र भेदः नास्ति गुणः तु भवत्येव ईकार निर्देशेपि गुणः भवति इकार निर्देशेपि गुणः भवति तत्र लाभः तु भवत्येव इति कृत्वा आचार्यः तत्र वदति इ च इति ह्रस्वः पाठः पश्यतु अत्र इ च इति ह्रस्वः पाठः ह्रस्वः सुपठः इति अर्थात् पर्याप्तमासीत् इति आचार्यस्य मतम् इकार तत्र तत्र एवमस्ति परन्तु तत्र ह्रस्वस्य इकारस्य विधौ आद्गुणेन घेयम् इति सिद्धे इति भावः तत्र तत्र पुनः तत्र अस्ति दीर्घोच्चारण सामर्थ्यं तु भाष्ये स्पष्टम् इति तत्र मनोरमाकारः उच्यते परन्तु वयम् इदानीं भाष्यं तु न पश्यामः अग्रे गच्छामः कुत्रचित् किञ्चित् सस्पेन्स् आवश्यकं तर्हि भाष्यं पठितुं मनः भवति अग्रे गच्छामः भृञो असप्ज्ञायाम् इति अग्रिमं सूत्रं भृञो असप्ज्ञायाम् इति पश्यतु अहं सर्वविवरणं करोमि चेत् कथम् अग्रे पुनः भवन्तः पठेयुः तेन कारणेन अहं केवलं सस्पेन्स् मध्ये स्थापयामि कुत्रचित् विषयान् तत्र भवन्तः स्वयम् अग्रे पठेयुः इदानीम् ई च खणः इत्यत्र ई इति दीर्घ ईकारस्य प्रयोजनं किं पश्यतु भाष्यम् इति इदानीं भवन्तः अन्वेषणं कुर्वन्तु किं भवति इति पश्यामः वयम् अन्यथा महाभाष्यं पुनः पठामः वयम् अस्तु भृजः असप्ज्ञायाम् इति अग्रिमं सूत्रं पश्यामः
सूत्रस्य विवरणं वयम् इतः पश्यामः। सूत्रमस्ति भृञो असप्ज्ञायाम् इति अस्ति खलु। साक्षात् गन्तुं शक्नुमः वयं। भृञः असप्ज्ञायाम् इति द्विपदं सूत्रं। तत्र भृञः असप्ज्ञायाम् इति द्विपदं सूत्रं। तत्र किं किं भवति इति पश्यामः वयं। भृञः इति पंचमी एकवचनं, भृञः इति पंचमी एकवचनं, तदनन्तरम् असप्ज्ञायाम् इति सप्तमी एकवचनं, सप्ज्ञा भिन्ने सप्ज्ञेतरे अर्थे इत्यर्थः, सप्ज्ञेतरे अर्थः इति अर्थः। तत्र क्यप् इति अनुवर्तते, क्यप् विधायकं सूत्रं, तदनन्तरं कृत् इति अनुवर्तते। तत्सर्वं यथा पूर्वं प्रत्ययः परश्च आद्युदात्तश्च कृत्याः धातोः इत्यादि अधिकाराः अपि भवन्ति। तत्र भृञ धातोः विषये, भृञः विषये तत्र किमस्ति, असप्ज्ञायाम् इति असप्ज्ञायां विषये भृञः धातोः असप्ज्ञायां विषये क्यप् प्रत्ययः भवति इत्यर्थः। तत्र असप्ज्ञायाम् इति अस्ति, यत्र सप्ज्ञा नास्ति, कस्यापि सप्ज्ञा नास्ति, तर्हि तस्मिन् अर्थे भृञ धातोः किं भवति, क्यप् प्रत्ययः भवति इति सूत्रार्थः। सूत्रार्थः तु स्पष्टः अस्ति। भृञ धातु अत्रापि पश्यामः। अत्र मनोरमा सिद्धान्तकौमुदीकारः तु अत्र सूत्रार्थः तु सिद्धान्तकौमुदीकारेण तु न दत्तः, परन्तु वयं पश्यामः अत्रापि पश्यामः मनोरमायामपि तथा किमपि न दृश्यते, भवन्तः द्रष्टुं शक्नुवन्ति। तेन कारणेन अस्माभिः काशिका आश्रयणीया। काशिकायां तु अर्थः स्पष्टः दत्तः अस्ति। पश्यतु, भृञ धातोः असप्ज्ञायां विषये क्यप् प्रत्ययः भवति इति काशिका। यदा कुत्रचित् काशिका एव आश्रयणीया भवति। सिद्धान्तकौमुदीकारः भवतां ज्ञानविषये सिद्धान्तकौमुदीकारस्य संशयः नास्ति, तेन कारणेन तत्र विवरणं न करोति। भवन्तः सर्वे अर्थं जानन्ति इत्येव सिद्धान्तकौमुदीकारः चिन्तयति। भृञः धातोः असप्ज्ञायां विषये क्यप् प्रत्ययः भवति इति अस्ति। वयं तत्र पश्यामः, तत्र किञ्चित् क्रियां तत्र पश्यामः। भृत्याः इति रूपं भवति, भृत्याः इति तत्र रूपमस्ति। तत्र वयं कथं प्रक्रिया भवति, भृ धातुः अस्ति खलु, भृञ् इति धातु, तत्र भृञ् इति अनुबन्धेन सह दत्तमस्ति, तदा अस्माकं कृते महत्त्वपूर्णमस्ति। भृञ् धातु, भृञ् भ अस्तु, एकनिमेषः, भृ इति बि, भृञ् इति धातु, भृञ्भरणे इति धातु अस्ति, तस्मात् भृञ्भरणे इति एक धातु अस्ति। तस्मात् एतदहं बुद्ध्या एव वदामि, तत्र भृञ्भरणे इत्येव धातु भवति। तत्र आचार्यः भृञ् इत्येव निर्देशं कृतवान् अस्ति, अन्यथा भृञ् इति दुभृञ् अस्ति, तेन कारणेन यत्र भरति इति यदस्ति तत्र भृञ्भरणे इति धातु, एतद् धातु अस्ति उभयपदी सकर्मक। भरति भरतः भरन्ति इति रूपं भवति, भरते भरेते भरन्ते इति रूपं भवति, सकर्मक अनिट् धातु अस्ति। तत्र तस्मात् धातोः इति भृ धातोः इदानीं किं भवति, क्यप् प्रत्ययः भवति। तत्र पश्यामः, भृ धातु ञित् अस्ति, ञित् ञकारः गतः अस्ति, तत्र पुनः करणीयं नास्ति। क्यप् प्रत्ययः यकारः भवति, क्यप् प्रत्यये भृ या इति भवति। तर्हि भृ या इति भवति चेत् किं भवति, ह्रस्वस्य पिति कृति तुक् इति सूत्रं स्मरतु, तुकागमः भवति। ह्रस्वस्य पिति कृति तुक्, अत्र एषः प्रत्ययः कः अस्ति, पित् अस्ति खलु, एषः प्रत्ययः पित् अस्ति, क्यप् प्रत्ययः तु पित् अस्ति।
क्यप् प्रत्ययः तु पित् अस्ति इति भवन्तः स्मरन्तु। तद् मुख्यतः स्मरणीयमस्ति। तेन कारणेन पित् अस्ति, क्यप् पकारः इति भवति। अनन्तरं पुनः तत्र ह्रस्वस्य पिति कृति तुक् इति तत्र तुकागमः तत्र किं भवति, रूपं जातमस्ति। इदानीं भृत्य इति रूपं भवति। भृत्य भृत्य इति रूपं भवति। राइट, प्रातिपदिकं भवति। भृत्य इति प्रातिपदिकं, भृत्य इति प्रातिपदिकात् पुनः सुप् प्रत्ययः भूत्वा तत्र भृत्यः इति रूपं भवति। भृत्यः इति सुप्रत्यये ऋत्वे विसर्गे तत्र भृत्यः इति रूपं भवति। अग्रे भृत्यः इति भवन्तः जानन्ति। राइट, भृत्यः इति रूपं भवति। राइट, भृत्यः इति अभवत्। पश्यामः वयम् इदानीम् अग्रे पश्यतु। भृत्यः इत्युक्ते कर्मकरः इत्यर्थः। भृत्याः कर्मकराः, तत्र संज्ञा नास्ति। भृत्याः कर्मकराः इति तत्र कामन् एक विशेषणमस्ति। तेन तत्र एतत् नास्ति। तदेव आचार्यः अत्र वदति भृजः असंज्ञायाम् इति। भृत्यः इति कस्यचित् नाम न भवति, संज्ञा न भवति। भर्तव्याः इत्यर्थः। भर्तव्याः इत्यर्थः। अयं क्रियाशब्दोऽयं न तु संज्ञा इति विवरणं कृतमस्ति। तत्र तत्र एवमस्ति, अयं शब्दः क्रियाशब्दः, परन्तु लोके एषः शब्दः संज्ञार्थे प्रयुज्यते। लोके लौकिकव्यवहारेषु कदाचित् एवं कालेन एषः संज्ञार्थे प्रयुज्यते। वयं वदामः खलु एषः भृत्यः अस्ति इति, तदेव नाम इति जातं, संज्ञा इव जातमस्ति इदानीं। तदेव आचार्यः तत्र बुद्ध्या एव प्रयोगं वदति, क्रियाशब्दः अयं न तु संज्ञा इति। परन्तु केवलं बहुभ्यः कालेभ्यः लोके एषः शब्दः संज्ञारूपेण प्रयुज्यते इति अस्माभिः ज्ञातव्यं, तावदेव। समश्च बहुलम् इति अत्र वार्तिकमस्ति। समश्च बहुलम् इति एकं वार्तिकं। समश्च बहुलम् इत्यस्य कः अर्थः? तत्र समश्च बहुलम् इत्युक्ते तत्र सम उपसर्गपूर्वक भृ धातोः किं भवति, बहुलेन क्यप् प्रत्ययः भवति इत्युक्ते वैकल्पिकं भवति, बहुलेन भवति यदा क्यप् प्रत्ययः भवति। अन्यथा किं भवति, क्यप् प्रत्ययः यदि न इति पक्षे ण्यत्तु प्रत्ययः भवति इति रूपद्वयं भवति। तत्र किं किं संभृत्याः संभार्याः इति। तत्रापि असंज्ञायामेव विकल्पार्थम् इदं वार्तिकं। विषयः असंज्ञायामेव अस्ति। यथा पूर्वं सूत्रे यद् असंज्ञायाम् इति अस्ति तद् अत्रापि अनुवर्तते। तत्र सम् उपसर्गपूर्वक भृत् भृञ्जधातोः किं भवति, विकल्पेन क्यप् प्रत्ययः भवति। विकल्पेन क्यप् प्रत्ययः भवति चेत् किं भवति, संभृत्याः इति तुकागम अत्र किमपि न करणीयं। तत्र संभृ इति भवति न, संभृ इति भवति। अत्रापि एवमेव करणीयं भवति। स अनन्तरं म संभृत् या, अत्रापि एवमेव करणीयं भवति। एवं रूपं भवति। संभृत्यः इति रूपं भवति। संभृत्यः इति रूपं भवति। राइट, संभृत्यः रूपं भवति। अन्यथा किं भवति, ण्यत्तु प्रत्ययः भवति। ण्यत्तु प्रत्ययः भवति चेत् तत्र किं भवति, अचोयिणिति इति तत्र वृद्धि भवति। संभार्य इति रूपं भवति। संभार्य इति तत्र रूपं भवति। संभार्याः इति बहुवचनमस्ति, बहुवचनरूपमस्ति तत्र दत्तमस्ति। अहं तु एकवचनं दर्शितवान् अस्मि। संभृत्याः इति बहुवचनम्, अन्यथा संभार्याः इति बहुवचनं भवति। तत्र किमपि नास्ति। तत्र ण्यत्तु प्रत्ययः भवति चेत् संभार्याः इति रूपम्। अस्तु, तद्भवन्तः जानन्ति संभार्याः इति। तत्र ऋहलोर्ण्यत् इति ण्यत्तु प्रत्ययः संभृ या, तत्र पुनः वृद्धि संभार या संभार्य इति रूपं भवति। संभार्य बहुवचने संभार्याः। असंज्ञायामेव विकल्पार्थम् इदं सूत्रम्, इदं वार्तिकम् इति।
तत्र एकः प्रश्नः आगतः इदानीम् असप्ज्ञायाम् इति किम् इति दलप्रयोजनं प्रतिपादयति। भृजो असप्ज्ञायाम् इति सूत्रे असप्ज्ञायाम् इति पदं किमर्थं तेन किम् इति तत्र अपरः शब्दः अस्ति असप्ज्ञायाम् यदि सप्ज्ञार्थः भवति चेत् तत्र किं न भवति तत्र अयं केप् प्रत्ययः न भवति तत्र तु नेत्तु प्रत्ययः भवति तदेव उक्तं नेत्तु प्रत्यये भार्या इति शब्दः भवति सप्ज्ञायां भार्याः क्षत्रियाः भार्याः नाम भरणीयाः यदा भरणं कर्तुं योग्याः इति क्षत्रियाः इत्यर्थः तत्र भरणीयाः भार्याः इति तत्र बहुवचनान्त क्षत्रियाः इति शब्दः क्षत्रियविशेषे अयं शब्दः रूढः अस्ति संज्ञायां भार्याः इति क्षत्रियाः इत्यर्थे रूढः अस्ति सः शब्दः संज्ञा अस्ति भार्याः इत्युक्ते बहुवचने यदि वयं वदामः भार्या भिन्ना अस्ति भार्या वधू इति शब्दः भार्या इति तस्मिन् विषये चर्चा अस्ति तर्हि भवन्तः पृच्छेयुः तर्हि भार्या इत्युक्ते कः अर्थः भवति इति स भिन्नः विषयः अत्र पश्यतु अत्र भार्या इति भार्याः नाम संज्ञार्थे क्षत्रियाः इत्यर्थः भार्याः इत्युक्ते तर्हि प्रश्नः एवमस्ति तत्र अथ कथं भार्या वधूरिति इति प्रश्नः तत्र पश्यतु तत्र एवं प्रश्नः अस्ति कः प्रश्नः अस्ति यदि भार्य शब्दः क्षत्रिय इति विशेषे क्षत्रिय इति अर्थे यदि रूढः अस्ति रूढः इति उक्तं खलु भार्याः नाम क्षत्रियाः भार्याः इति शब्दस्य कः अर्थः क्षत्रियाः इत्यर्थः यदि एवं भार्याः इति शब्दः क्षत्रिय इत्यर्थे यदि रूढः भवति चेत् वधू पत्नी इत्यादि अर्थे भार्या इति शब्दस्य प्रयोगः भवति तत् कथं भवति इति प्रश्नः स्पष्टः अर्थात् भार्याः क्षत्रियाः इति रूढः अस्ति इति भवन्तः वदन्ति तत्र तस्मिन् अर्थे रूढः तर्हि कथं वधू इत्यर्थे भार्या शब्दस्य प्रयोगः भवति इति चेत् तत्र संज्ञायां समजनिषदा इति सूत्रेण तत्र वस्तुतः किं भवितुम् अर्हति तत्र स्त्रियां क्तिन् इति सूत्रेण स्त्रियाम् इति अनुवृत्तिं कृत्वा तत्र एवं भवितुं संज्ञायां समजनिषदा इति सूत्रेण तत्र पुनः केप् प्रत्ययः भवितुम् अर्हति स्म इति एकं विषयं वदति तर्हि एवं भवति चेत् भृत्या इति शब्दः भवति स्म न तु भार्या इति शब्दः भवति स्म वधू इत्यर्थे तर्हि भार्या इति शब्दस्य प्रयोगं कथं भवति इति कारणं किमस्ति तत्र एवमस्ति यदि स्त्रीत्व कारणं तत्र एवमस्ति तत्र संज्ञायां समज इति केपाभाव्यम् इति अस्ति केप् प्रत्ययेन भवितव्यमस्ति तत्र एकं सूत्रमस्ति तदहं दर्शयामि तद् सूत्रसङ्ख्यां न स्मरामि समज एकनिमेषः किञ्चित् कदाचित् अग्रे भविष्यति अहं पश्यामि एकनिमेषः अष्टाध्यायी संख्या तृतीय अध्यायस्य तृतीय पादे 99 सूत्रमस्ति अष्टाध्यायी संख्या का अस्ति 3399 पश्यामः तद् अत्र एवं तद् गृह्णाति वा इति मम संशयः 3399 न भवति न ददाति तथा न भवति एकनिमेषः अहं पश्यामि कुत्रचित् उपायः भवति एकनिमेषः कुत्रचित् अहम् अन्यत्र सर्च् कृतवान् एतत् सूत्रमस्ति पश्यतु किञ्चित् दीर्घं सूत्रं संज्ञायां दीर्घं सूत्रमस्ति तत्र एतेन सूत्रेण
तत्र वस्तुतः किं विधीयते इत्युक्ते भावार्थे तत्र क्यप् विधायकं सूत्रमस्ति एतत् क्यप् समजादिभ्यः धातुभ्यः स्त्रियां क्यप् प्रत्ययः भवति इत्यर्थः तत्र क्रिया इत्यर्थे भृ धातु अस्ति खलु तत्र भृ धातोः तत्र एतेन सूत्रेण तत्र किं भवितुम् अर्हति स्म समजादि धातुभ्यः तत्र एवं क्यप् भवितुम् अर्हति स्त्रियां तिन् इत्यधिकारे यदि भवति चेत् भृत्या इति तत्र रूपं भवितुम् अर्हति स्म इति एतस्य पक्षः तत्र एकवारं टेक्स्ट् पश्यामः इह हि संज्ञायां समज इति क्यपाभाव्यम् इति अस्ति परन्तु सा वदति संज्ञापर्युदासस्तु पुंसि चरितार्थः इति वदति इत्युक्ते तत्र एवमस्ति संज्ञायां समजनि इति सूत्रेण क्यप् भवितुम् अर्हति स्म यदि भृत्या इति शब्दः असंज्ञा इति भवति तर्हि तत्र असंज्ञायाम् इति शब्दः यः अस्ति तद् केवलं पुल्लिङ्गे एव भवति स्त्रीलिङ्गे न भवति इत्यपि यदि एक पक्षः यदि वयं स्वीकर्तुं शक्नुमः केवलं पुल्लिङ्गे भवतु किं यदा असंज्ञायाम् इति स्त्रीलिङ्गे न भवेत् इति वयं पक्षं स्वीकुर्मः चेदपि तत्र एषः वदति तत्सर्वं एतादृशप्रश्नाः भवन्ति तत्र भिन्नभिन्नप्रश्नाः भृत्या इति रूपं भवितुम् अर्हति खलु अन्यथा एषः असंज्ञायाम् इति शब्दः केवलं कुत्र पुल्लिङ्गे एव चरितार्थः भवति वा इत्यादि भिन्नभिन्नप्रश्नाः अत्र उपस्थापिताः परन्तु एतत् सर्वम् उपस्थाप्य आचार्यः वदति एतत् सर्वं सत्यमस्ति एतत् सर्वम् अहं न इति न वदामि अर्थात् भवितुम् अर्हति परन्तु आचार्यः वदति भवताम् एतत् मतं सम्यक् नास्ति आचार्यस्य मतं भिन्नमस्ति तत्र भवन्तः यद् वदन्ति तत् सत्यं नास्ति तत्र भार्या इति शब्दस्य प्रयोगः भिन्नः अस्ति तदर्थम् आचार्यः इति किं वदति इत्युक्ते तत्र बिभर्तेः भृ इति दीर्घान्तात् क्रियादेः वा ण्यत् भवति क्यप् तु भरतेरेव इति आचार्यः स्पष्टं कथयति तत्र धातुद्वयमस्ति धातुत्रयमस्ति तत्र भृञ्जभरणे इति एकं धातु वयं तत् पूर्वं दृष्टवन्तः एकनिमेषं वयं पश्यामः तत्र पश्यतु भृ इति वयं यदा कुर्मः सर्च तत्र किं किं पश्यन्ति इति भवन्तः पश्यन्तु तत्र पश्यतु एतद् डु भृञ्जधारणपोषणयोः इत्यपि अस्ति भृञ्जभरणे इति एकः धातुः अस्ति डु भृञ्जभरणे इति अपरः एकः धातुः अस्ति इतोपि तत्र भृ इति धातुः अस्ति तत्र एवं धातुत्रयमस्ति तादृशमस्ति तर्हि एकः धातुः अस्ति भृञ्जभरणे अपर धातुः अस्ति डु भृञ्जभरणे इति अपर धातु धारणपोषणयोः इति अस्ति एतद् विहाय भृ इति बिभर्ति इति यद् रूपं भवति तदेकवारं पश्यामः तदपि दर्शयामि अहं बिभर्ति इति भवति खलु एकनिमेषः तत्र भृ इति धातु भवति तत्र भृ इति मुद्रणे समस्या भवति तदेकवारम् इतः कॉपी कृत्वा पश्यामः वयम् एकनिमेषः अहं दर्शयामि तदपि धातुं दर्शयामि तथापि अस्ति एकनिमेषः मनोसिद्धान्तकौमुद्याम् अस्ति का सूत्रसङ्ख्या आसीत् अस्माकं 2861 अहमेकं धातुम् अन्विषन् अस्मि तद् भृञो असंज्ञायाम् इतः वयं पश्यामः न भवति अस्तु भृ इति धातु अस्ति भृ इति अस्ति तत् यदा पुनः समयानुसारं पश्यामः
तत्र सर्वम् एतदेव आगच्छति, भृ इत्येव आगच्छति, एतद् अपरधातु तु नायाति। यदा पूर्वं यदा दृष्टं तदा समस्या अत्रापि अस्ति। एनिवे अस्तु नाम तत्र एतदेव स्वीकृत्य वयम् अग्रे गच्छामः। तत्र डु भृञ्जधारणपोषणयोः इति धातुः अस्ति, तदनन्तरं भृ इति धातुः अस्ति। उभाभ्यामपि धातुभ्यां तत्र एतत् रूपस्य सिद्धिः भवति। भृ भर्त्सने भरणे अपि इति धातु। भृ धातु भवन्तः नोट् कृत्वा स्थापयन्तु। भृ धातु भरणे भर्त्सने इति धातुः अस्ति। भरणे भर्त्सने अपर धातुः अस्ति किमस्ति? भृ डु भृञ्जधारणपोषणयोः इति धातुः अस्ति। भृञ्जधारणपोषणयोः इति धातु, अनन्तरं भृ भर्त्सने भरणेपि इति धातुः अस्ति। ततः ण्यत्तु प्रत्ययः एव भवति, ततः क्यप्पु प्रत्ययः न भवति इति आचार्यस्य मतं। तर्हि तत्र प्रमाणं किमस्ति इत्युच्यते चेत् तत्र आचार्यः एकं परिभाषां दर्शयति। तत्र वयं पश्यामः परिभाषा का अस्ति इत्युक्ते तत्र एवमस्ति, बिभर्तेः भृ इति द्वयं। बिभर्तेः इति तत्र डु भृञ्ज धारणपोषणयोः भृ इति धातु धारणे, तत्र भृ इति धातु भर्त्सने भरणेपि एतयोः दीर्घान्तात् क्रादिगणपठित धातु, ततः क्रणादेः वा ण्यत्, अर्थात् एतत् डु भृञ्ज धारणपोषणयोः इति धातोः ण्यत् भवितुमर्हति, अन्यथा भृ इति धातोः ण्यत् भवितुमर्हति। तस्मात् भार्या इति रूपस्य सिद्धिः भवति। तत्तु भृञ्जभरणे इति धातोः नास्ति इति आचार्यस्य मतं। भृञ्जभरणो तर्हि कस्य किं तस्य कृते प्रमाणम् इति चेत् तत्र आचार्यः एतां परिभाषां दर्शयति। किमस्ति? तदनुबन्धकग्रहणे। अत्र भवन्तः पश्यन्तु, अयम् इदानीं भवतां पुरतः इदानीं परिभाषयन्तु शेखरो नाम ग्रन्थः दृश्यते। परिभाषयन्तु शेखरे तत्र एतद् भवन्तः द्रष्टुं शक्नुवन्ति। तदनुबन्धकग्रहणे न अतदनुबन्धकग्रहणं अनुबन्धकस्य इति एका परिभाषा अस्ति। पश्यतु, तदनुबन्धकग्रहणे न अतदनुबन्धकस्य इति परिभाषा। एतदनुसारम् आचार्यः सूत्रे यदि अनुबन्धेन सह यदि धातु निर्देशं करोति तर्हि तत् कार्यं तस्मिन् अनुबन्धघटिते धातौ एव भवति, अन्यत्र न भवति। तस्मात् धातोः एव भवति, अन्य धातोः न भवति। समानरूपेषु अन्य अन्य धातवः भवन्ति। यदा डु भृञ्ज इति धातोः अपि भृ इत्येव मूलं भवति। भृञ्ज भरणे इति धातोः अपि भृ इत्येव दृश्यते। भृ इति धातोः अपि भृ इत्येव दृश्यते। तर्हि सर्वत्र भृ इति अस्ति चेदपि अत्र असंज्ञायां क्यप् इति नियमः कुतः भवति? आचार्यस्य निर्देशः कः? आचार्यस्य निर्देशः स्पष्टं भृञ्ज इति निर्देशः। तर्हि यत्र ञकारः तत्र अनुबन्धः निर्दिष्टः, डु अनुबन्धः न निर्दिष्टः, भृ इति ञित् नास्ति, तादृश अनुबन्धः अपि न निर्दिष्टः। तर्हि स्पष्टमस्ति, एतत् परिभाषा भवन्तः सर्वदा स्मरन्तु, तदनुबन्धकग्रहणे न अतदनुबन्धकस्य इति एतत् नोट् करणीयम्। अर्थात् यत्र अनुबन्धसहितनिर्देशः अस्ति चेत् तस्मादेव धातोः भवति, अन्य तादृशधातोः न भवति इत्यर्थः। तत् भृ धातोः विषये कन्फ्यूषन् भवति। यदा भृञ्जभरणेपि भृ इत्येव दृश्यते, डु भृञ्जधारणपोषणयोः इत्यत्रापि एवमेवं भृ दृश्यते, तर्हि उभयत्रापि क्यप् भवति वा? न भवति। उभयत्रापि क्यप् न भवति, केवलं भृञ्ज इत्यत्र एव क्यप् भवति इति एतया परिभाषया आचार्यः तत् समर्थयति। तदेव अत्र उक्तमस्ति सिद्धान्तकौमुद्यां। भवन्तः पश्यन्तु, तदनुबन्धकग्रहणे इति परिभाषया इति एषा परिभाषा अस्ति। अत्र अन्यधातूनां ग्रहणं न भवति। तत्र भृञ्ज इत्युक्ते केवलं भृञ्जधातोः ग्रहणं भवति, तस्मादेव क्यप् भवति। अन्यद् भवन्तः यदा क्यप् भाव्यम् इति पूर्वसूत्रं दर्शितं,
अन्यथा संज्ञा पर्युदासस्तु पुंसि चरितार्थः भवतु, पुल्लिङ्गे भवतु, स्त्रीलिङ्गे तु ण्यत् अपि भवतु इत्यादिकं न भवति। पुल्लिङ्गे स्त्रीलिङ्गे इति भेदः नास्ति। अत्र स्पष्टं भृञ्जधातोः क्यप्पु प्रत्ययः भवति असंज्ञायाम्। अनन्तरं तत्र भार्या इति शब्दस्य व्युत्पत्तिः तु तद्भवताम् इच्छा। भवन्तः भ्रूधातोः अहं बुद्ध्या एव उक्तवान्, भवन्तः भ्रूधातोः अपि कर्तुं शक्नोति। अनन्तरं भवन्तः डुभृञ् धारणपोषणयोः इत्यस्माभिः कर्तुं शक्नोति। एतद् धातुः अस्ति खलु, डुभृञ् धारणपोषणयोः इति धातोः अपि भार्या इति विभर्तेः इति अस्ति खलु, विभर्तेः इति। एतस्मात् धातोः भार्या इति शब्दः निष्पद्यते। अपर धातु अहम् उक्तवान्, भृ इति धातुः अस्ति, भृ धातुः अस्ति। तस्य कः अर्थः भवति इत्युक्ते तत्र एवमस्ति, तत्र कोऽपि पाकं करोति, किं भवति इति दर्शयामि। कः अर्थः अस्ति अत्र? एकनिमेषः। भर्त्सने इति अर्थः भर्त्सने इति अस्ति। भृ इति धातु दीर्घान्त धातु अस्ति। भृ इति धातोः अर्थः अस्ति भर्त्सने। अनन्तरं तत्र अपरः अपि अर्थः अस्ति, भर्त्सने अपि अस्ति, भरणे अपि अस्ति। कः सः अस्ति? भरणे इति द्वयोः अस्ति। भरणे इति अस्ति। एतत् अर्थद्वयमस्ति। एतत् अर्थद्वये तत्र भृ धातुः अस्ति। एतस्मादपि भार्या इति शब्दः निष्पद्यते, अर्थात् ण्यत्तु प्रत्ययः भूत्वा। तर्हि भर्त्सनं कर्तुं योग्यम् इत्यर्थेपि भार्या इति शब्दः भवति। तस्मात् अहम् एतस्मिन् पक्षे नास्मि। अहं डुभृञ् धारणपोषणयोः इति धातोः भार्या। भवन्तः एतद् अहं किमर्थं कृतवान् इति न ज्ञातवन्तः। एतस्य अर्थः कः भवति? भर्त्सितुं योग्या भार्या, भरणार्थं योग्या भार्या। तस्मात् अहम् एतस्य निष्पत्तिं न करोमि। अहम् एतस्मात् धातोः करोमि धारणपोषणयोः इति धातोः अहं भार्या शब्दस्य निष्पत्तिम् अहम् इच्छामि। भृ भर्त्सने भरणे धातोः भार्या शब्दस्य निष्पत्तिं मम अनुमतिः नास्ति। एवं मम वर्गे भी अधिकतया महिलाः एव सन्ति इति कृत्वा मया तु एतेन धातुना सह गन्तव्यम्, अन्यथा कष्टं भवति। अस्तु, नाम अग्रे गच्छामः। एतत् सर्वं किञ्चित् व्याकरणेपि कुत्रचित् कामेडी भवति, बहु अल्पमेव भवति। वैयाकरणाः कदापि न हसन्ति। वैयाकरणाः सदा बहु गौरवशालिनः भवन्ति। अस्तु, अग्रे गच्छामः। इदानीम् एतस्मिन् सूत्रे इतोपि किं चर्चनीयमस्ति? अहं पश्यामि पूर्णचर्चाः जाताः सन्ति। अहं जानामि एतस्मिन् सूत्रे अहं विवरणं न कृतवान्, बुद्ध्या एव न कृतवान्। एतत् किञ्चित् दीर्घं सूत्रं, पुनः बहु विलम्बः भवति मम। अस्तु, नाम एकवारं पूर्णं पठामः। भृत्याः कर्मकराः भर्तव्याः इत्यर्थः। क्रियाशब्दोऽयं न तु संज्ञा, समश्च बहुलम् इति वार्तिकम्। तत्र सम उपसर्गपूर्वक भृ धातोः भृञ् धातोः क्यप् प्रत्ययः विकल्पेन भवति। तर्हि सम्भृत्याः अन्यथा ण्यत् भवति। संभार्याः इति रूपद्वयं भवति। असंज्ञायां किम् इति असंज्ञायामेव विकल्पार्थमिदं वार्तिकम्। संज्ञायां तु न भवति। संज्ञायां तु भार्याः नाम क्षत्रियाः इति तत्र रूढि। भार्याः इत्युक्ते बहुवचने भार्याः नाम क्षत्रियाः इत्यर्थः। तर्हि प्रश्नः, अथ कथं भार्या वधूरिति? तत्र इह हि संज्ञायां समज इति क्यप् वा भाव्यं क्यपा भाव्यम् इति एकः प्रश्नः। अत्र तु क्यप्पेव भवितुमर्हति। भृत्या क्यप् भवति चेत् भृत्या इति रूपं भवति, तद् भवन्तः जानन्तु। भार्या भृत्या नास्ति, भार्या भृत्या नास्ति, भार्या भार्या अस्ति।
तर्हि कथं भार्या वधूः इति प्रयोगः कथं भवति इति तर्हि प्रश्नः संज्ञापर्युदासस्तु पुंसि चरितार्थः तत्र संज्ञापर्युदासः नाम न संज्ञायाम् इति असंज्ञायाम् इति पर्युदासः अत्र न लोप तत्र लोप विषयः अस्ति संज्ञायाः व्यावृत्तिः अस्ति खलु संज्ञार्थे इति संज्ञापर्युदासः तु पुंसि चरितार्थः पुल्लिङ्गे चरितार्थः भवतु स्त्रीलिङ्गे मास्तु इति सत्यम् आचार्य भवता यदुक्तं तत्सर्वं सत्यं परन्तु आचार्यस्य पक्षः भिन्नः सः वदति बिभर्तेः इत्युक्ते डु भृञ्यधार बिभर्तेः इति धातुनिर्देशः बिभर्तेः इति धातुनिर्देशः बिभर्तेः इति कस्य धातोः निर्देशः डु भृञ्य धारणपोषणयोः इति बिभर्तेः इति डु भृञ्य धारणपोषणयोः इति धातुनिर्देशः तदनन्तरं भृ इति अपर धातुनिर्देशः एवं धातुनिर्देशद्वयम् इति दीर्घान्त क्रियादेः वा ण्यत्तु भवितुमर्हति क्यप्तु भरतेरेव क्यप् तु कस्यैव भवति भृञ् भरति इत्येव भवति अन्यत्र न भवति किमर्थं तस्य प्रमाणं तदनुबन्धकग्रहणे न अतदनुबन्धकस्य इति तत्र परिभाषा नियमः परिभाषा भवता नोट् करणीयमस्ति तदनुबन्धकग्रहणे न अतदनुबन्धकस्य इति परिभाषा एवं तत्र एषः विषयः समाप्तः अग्रे मृजेर्विभाषा इति सूत्रं वयं श्वः पश्यामः अत्रेण वर्गस्य समाप्तिं कुर्मः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः